विश्ववेदाः स्वस्ति नस्ताक्षरिष्ठनेमि स्वस्ति नो बृहस्पतिर्दधातु। दीपज्योतिः परं ज्योतिः दीपज्योतिर्जनार्दन दीपो हरतु मे पापं दीपज्योतिर्नमोऽस्तु ते। शुभं करोति कल्याणं अयोग्यं सुखसम्पदा द्वेषबुद्धिविनाशाय आत्मज्योतिः नमोऽस्तु ते। आत्मज्योतिः प्रदीप्ताय ब्रह्मज्योतिः नमोऽस्तु ते। ब्रह्मज्योतिः प्रदीप्ताय गुरुज्योतिः नमोऽस्तु ते। नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात्। महालक्ष्म्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात्। नन्दनन्दाय विद्महे यशोदानन्दनाय धीमहि तन्नो कृष्णः प्रचोदयात्। भास्कराय विद्महे दिवाकराय धीमहि तन्नो सूर्यः प्रचोदयात्। अंजनीसुताय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात्। चतुर्मुखाय विद्महे हंसरूढाय धीमहि तन्नो ब्रह्मा प्रचोदयात्। परमहंसाय विद्महे महाहंसाय धीमहि तन्नो हंसा प्रचोदयात्। श्रीतुलस्यै विद्महे विष्णुप्रियाय च धीमहि तन्नो वृन्दः प्रचोदयात्। वृषभानुजाय च विद्महे कृष्णप्रियाय च धीमहि तन्नो राधा प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। मन्त्रपुष्पा